नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ गुरुर्ब्रह्मा गुरुर्विष्णो गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ಓಂ ಶ್ರೀಂ ಹ್ರೀಂ ಸರಸ್ವತ್ಯೈ ನಮಃ ಹರಿ ಹರಿ ಓಂ ಅಂಡ್ ವೆಲ್ಕಮ್ ಟು ಅನದರ್ ಸೆಷನ್ ಆಫ್ ಗೀತಾ ಯೋಗ ಎಲ್ಲ ಆತ್ಮಜ್ಯೋತಿಗಳಿಗೆ ಆಧಾರದ ಸ್ವಾಗತ ಇವತ್ತು ನಾವು ಹದಿನೆಂಟು ಹತ್ತೊಂಬತ್ತು ಇಪ್ಪತ್ತು ಕಲ್ಯಾಣ As usual, you'll hear Padmaji's voice and my voice repeating. So, all of you, please be on mute and repeat loudly. Let us begin now. Drupadaha. Drupadaha. द्रौपदेय द्रौपदेय चर्व सर्वश पृथ्वी पृथ्वी पते पते सौभद्र सौभद्र च महा महा शंखा शंखा दध् दु पृथक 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 द्रुपदो द्रौपदेयाच द्रुपदो पृथ्वीपते सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः सौभद्रश्च महाबाहुः शङ्खान्दधमुः पृथक् पृथक् शङ्खान्दधमुः पृथक् पृथक् द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान्दधमुः पृथक् पृथक् सौभद्रश्च महाबाहुः शंखा दु पृथक् पृथक द्रुपदो द्रौपदेय पृथिवीपते सौभद्रश्च महाबाहुः शंखा दध्मु पृथक् पृथक द्रुपदो द्रौपदेयाश्च सर्वशः द्रुपदा द फैव् सन्स् आफ् द्रौपदी एण्ड् द मैटि आर्ड् अभिमन्यु सन् आफ् सुभद्रा ಆಲ್ ಆಲ್ಯೂ ದೇರ್ ರೆಸ್ಪೆಕ್ಟಿವ್ ಕಾನ್ಶಿಯಸ್ ಓ ರೂಲರ್ ಆಫ್ ದ ಅರ್ಥ್ ದೃಪದ ದ್ರೌಪದಿಯ ಐದು ಮಕ್ಕಳು ಮತ್ತು ಸುಭದ್ರೆಯ ಮಗನಾದ ಪರಾಕ್ರಮಶಾಲಿಯಾದ ಅಭಿಮನ್ಯು ಎಲ್ಲರೂ ತಮ್ಮ ತಮ್ಮ ಶಂಖಗಳನ್ನು ಊದಿದರು ಓ ಭೂಮಿಯ ಅಧಿಪತಿ सह सोष घोष धाराष्राण धाष्राण हृदया हृदया व्यदारयत व्यदारयत नभ नभ चृथिवी पृथिवी

ृदयानि व्यधारयत् नभश्च पृथिवीं चैव नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् तुमुलोऽभ्यनुनादयन् सघोषोधार्तराष्ट्राणा ृदयानि व्यदारयत् सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् नभश्च पृथिवीं चैव सघोषोधार्तराष्ट्राणाम् हृदयानि व्यधारयत नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् सघोषोधार्तराष्ट्राणाम्

ಭೂಮಿಯಾದ್ಯಂತ ಗುಡುಗಿತು ಮತ್ತು ಓ ಧೃತರಾಷ್ಟ್ರನೇ ನಿನ್ನ ಮಕ್ಕಳ ಹೃದಯಗಳನ್ನು ಚೂರು ಚೂರಾಗಿಸಿತು ಅಥ ಅಥ ವ್ಯವಸ್ಥಿತಾನ್ ವ್ಯವಸ್ಥಿತಾನ್ ದೃಷ್ಟ दृष्टवा कपि, ध्वजः ध्वजः प्रवृत्ते प्रवृत्ते शस्त्र शस्त्र संपाते संपाते धनु धनुः उद्यम्य उद्यम्य पाण्डवः पाण्डवः अथ व्यवस्थितान् दृष्ट्वा अथ व्यवस्थितान् दृष्ट्वा धार्तर राष्ट्रान् कपिध्वजः धार्तराष्ट्रान् कपिध्वजः प्रवृत् ते शस्त्रसम्पाते प्रवृत्ते धनुरुद्यम्य पांडवः अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः अथ व्यवस् स्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डव स्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः

ಹೊಂದಿದ್ದ ಪಾಂಡುವಿನ ಮಗ ಅರ್ಜುನನು ತನ್ನ ಧನುಸ್ಸನ್ನು ತೆಗೆದುಕೊಂಡನು ದಿಸ್ ಬಿ ಕಮ್ ಟು ದ ಎಂಡ್ ಆಫ್ ಟುಡೇಸ್ ಪ್ರಾಕ್ಟೀಸ್ practice ದ ಪ್ರೇಯರ್ ಇಫ್ if anyone ಹ್ಯಾಸ್ ಎನಿ any questions or ನೀಡ್ any ಹೆಲ್ಪ್ ಪ್ಲೀಸ್ stay back ಏನಾದ್ರೂ ಸಹಾಯ ಬೇಕಿದ್ರೆ ಅಥವಾ ಏನಾದರೂ ಇದ್ರೆ ದಯವಿಟ್ಟು ಉಳ್ಕೊಳ್ಳಿ ಪ್ರಾರ್ಥನೆ ಆದ್ಮೇಲಿಂದ सद्गमय सद्गम तमसोम ज्योतिर्गमय मृत्योर्मा अमृत गमय शातिशाति करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु Hari Om, That's sri Shri Guru Bhyo Namaha. Hari Om, and thank you for joining, everyone. Thank you, Hari Om, thank you. Both. Thank you. Thank you both. Hari Om. Hari Om, dear. Hari Hari Om. Hari Om thank you Adium. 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 Adium.